इयं संवार्ता एप्रिल मासविशिष्टं वार्तापत्रं वृत्तनिवेदिका डॉक्टर श्रीवरदा माळगे। प्रसिद्धः युवसंस्कृतपण्डितः डॉक्टर जम्मलमडक श्रीनिवासः भारतीयज्ञानपरम्परायाः प्रसारार्थं विश्वस्तरे नैके अवसराः वरिवृध्यन्ते च इति शास्त्रविद्यागुरुकुलेन आयोजितायां डॉक्टर के.रा. जोशी व्याख्यानमालायां प्रत्यपादयत्। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य रामटेक मुख्यालये अतिथिगृहे भारतरत्न डॉक्टर बाबासाहेब आम्बेडकर वर्याणां जयन्ती निमित्तं मान्यानां कुलगुरुणा डॉक्टर अतुलवैद्यवर्येण कर्मचारिगणैश्च डॉक्टर बाबासाहेब आम्बेडकराणां स्मरणपूर्वकम् अभिवादनं कृतम्। राष्ट्रीय सेवा योजना संचालक डॉक्टर जयवंत चौधरी वर्याणां निदेशे छात्रलिखितायाः संविधानस्य मराठी संस्कृत प्रास्ताविकायाः उद्घाटनं पठनं च मान्यानां कुलगुरूणां डॉक्टर अतुलवैद्यमहोदयानाम् उपस्थितौ सम्पन्नम्। आम्बेडकर जयन्तीम् उपलक्ष्य आयोजिते व्याख्याने आम्बेडकरवर्याणां राष्ट्रनिर्माणे असामान्य योगदानेनैव ते विश्वमानवरूपेण प्रतिष्ठिता इति प्रख्यातैः आम्बेडकर अभ्यासकैः डॉक्टर पूर्णचन्द्र मेश्रामवर्यैः प्रतिपादितम्। वेदाङ्गज्योतिषविभागनिर्मितायाः भारतीयदिनदर्शिकायाः मान्यानां कुलगुरूणां डॉक्टर अतुलवैद्यवर्याणां प्राचीनभारतीयविज्ञानमानव्यशास्त्रसंकायाध्यक्षाणां प्राध्यापक कृष्णकुमार पाण्डेयवर्याणां प्राध्यापक प्रसाद गोखलेवर्याणां तथा च भारते प्रख्यातानां संस्कृतविदुषां सन्निधौ प्रकाशनम् अभवत्। कविकुलगुरु कालिदास संस्कृतविश्वविद्यालयस्य शिक्षणशास्त्रसंकायाध्यक्षाः प्राध्यापिकाः ललिता चन्द्रात्रे महोदयाः, प्राचीनभारतीयविज्ञानमानव्यशास्त्रसंकायाध्यक्षाः प्राध्यापकाः कृष्णकुमार पाण्डेयवर्याः, भारतीयधर्मतत्त्वज्ञानसंस्कृतिसंकायस्य अधिष्ठातृचराः प्राध्यापकाः मधुसूदन पेन्नावर्याः च वरिष्ठप्राध्यापकत्वेन समुत्कर्षिताः। तेषां पदोन्नतये कुलगुरुभिः डॉक्टर अतुलवैद्यवर्यैः सर्वेपि अभिनन्दिताः च। प्राचीनभारतीयविज्ञानमानव्यशास्त्रसंकायस्य अधिष्ठाता प्राध्यापकाः कृष्णकुमार पाण्डेयवर्याः केन्द्रीयसंस्कृतविश्वविद्यालयस्य भगवान् दास आदर्श संस्कृत महाविद्यालये हरिद्वारे प्राचार्यपदे नियुक्ताः। विश्वविद्यालयेन तत्सत्कृतये उत्कर्षसमारोहः आयोजितः आसीत्। तदवसरे सः अवोचत्, अहं विश्वविद्यालयं प्रति तस्य सर्वान् कुलगुरून् प्रति च आजन्म कृतज्ञः भवेयम् इति। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य कुलगुरुपदपूर्तये आवेदनप्रक्रिया आरब्धा। मे मासस्य 29 दिनाङ्कं यावद् आवेदनप्रक्रिया प्रचलिष्यति। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य रामटेक वारंगा परिसरयोः भारतीय दर्शन विभागद्वारा आचार्य भारती व्याख्यानमालायां शंकराचार्य जयन्ती निमित्तम् आन्तर्जालीय माध्यमेन विशिष्टं व्याख्यानम् आयोजितमासीत्। तत्र राष्ट्रीय संस्कृत विश्वविद्यालयस्य प्राध्यापक सतीशः के.एस्., केन्द्रीय संस्कृत विश्वविद्यालयस्य वेदव्यास परिसरस्य सहनिदेशकः प्राध्यापक मंजुनाथः एस.जी. तथैव शाम्भवी विद्यापीठस्य निदेशकः प्राध्यापक भरतकुमार व्यासः च स्वव्याख्यानेषु श्रीशंकराचार्याणां जीवनं, दर्शनं, तत्त्वज्ञानं च उपस्थापितवन्तः। इति संवार्ता समाप्ता। शुभदिनम्।